बृहस्पतिदिनमिमन्तानो द्वारिष्ठं जतनग्गु समिमं तदातो विश्वे देवास इयमादयं दामो प्रतिष्ठ। ॐ हृदयाय नमः। ॐ मा अवोदग्निः समिता जनानां प्रतिदिनमिवायते मुखासं जवा इव प्रभयामुज्जिहाना प्रभा नवस्रते नाकमच। ओम शीर्षे स्वाहा। जय श्री राम। देवो अरदिं पृथिव्या वैश्वानरमृत आजातामग्निम् अविगो सम्राजमतिथिं जनानां सन्नावत्रं जनयं तदेव शिखाय वषट्। ॐ मा वर्माणि ते वर्मणा साधयामि सोमस्वमृतेनानुवस्तं मा उरुर्वरीयो वरुणस्ते कृणु उदयं तन्तवानु देवा मदन्तु कवचाय। विश्वतच्छशिवृतं विश्वसंभाव्यां धमादिकं प्रातिर्या वा भूमि जनयं देव एकः नित्रत्राय वषट्। आनस्तोके तनये मान आयुषमानो गोकुमानो अश्वे घुरीरिकः मानो वीरानुद्रवामिनो वधीर्हविक्मन्तः सदमित्वा हवामहे। हवामहेऽस्त्राय फट्। जय नित्यं महेशं मृतकीर्णवं जारुचन्द्रावदंसं कृष्णां नल्भूषणाङ्गं नृणावीयसंदण्डं पदवासीनं समन्तासुतमवर्गणैर् जागृकीर्तं वदानं निःश्वासं विश्ववन्तं विश्ववन्तं निखिलवहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये। हर हर महादेव शम्भो। हरि ओं गणानन्त्वा गणपतिं हवामहे प्रियाणन्त्वा प्रियपतिं हवामहे निधिरन्त्वा निधिपतिं हवामहे असो मम अहमजानि गर्भतमा त्वमजासि गर्भतं मा गायत्री कृष्णजगत्यानुष्टुभङ्ग्या सा बृहतुष्णिका गगुसूजीविषं यन्द्वा दिवदा च सदुपदा श्रीपदा च शकटपदा विचन्दा च शशचन्दा सूजीविषं यन्द्वा सहस्तोमा सहचन्दस आवृतः सभ्रमारिभयः सप्तदिव्याः पूर्वेहामन्तावनदिशधीरा अन्नवाले वीरेरत्यो नरश्मिन्न ॐ मा जाग्रतो दूरमुदैति दैवं ददतु तथैवैति दूरङ्गमं ज्योतिर् अन्तन्नवे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो गणे किलोचने गृह्णवन्ति विदधे कुधीरा तदपूर्वं चक्षवन्तः प्रजानं तन्नवे मनः शिवसङ्कल्पमस्तु च प्रज्ञानमुदचेतो धृतस्य ज्योतिरं दरमृतं प्रजासु तस्मान्नरिते किञ्चन कर्मक्रियते तन्नमे मनः शिवसङ्कल्पमस्तु तेजैतं भूतं भुवनं भविष्यद्परिगृहीतं हृदेन सर्वं तेन स्थायते सप्तभूता तन्नमे मनः शिवसङ्कल्पमस्तु यस्मिन् निर्जः समाजजुगुके यस्मिन् प्रतिष्ठिता रतनापविवारः यस्मिन् चित्तकुसरमोदं प्रजानं तन्नमे मनः शिवसङ्कल्पमस्तु सुखारतिर्श्वनिवजन्मनुज्ञां नीयते भीषुर्वाचिन इव चित्रादिष्टं जदजिरं जविष्ठं तन्नमे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सादृशीरिखा पुरुषः साद्राक्षः सुद्रवात सभूमिगु सर्व तस्मृत्वात् तिष्ठदशाङ्गुलं पुरुष एवेदगु सर्वं जद्भूतं चक्षवाव्यं उतामृतशेषाणो जलं नेनातिरोहते एतावानस्य महिमातु अयांश पुरुषः पादोश विश्वाभूतानि त्रिपादस्य अमृतं देवि त्रिपादोर्ध उदयपुरुषः पादोषे अभवत् पुनः ततो विग्रामस्य शेणं शणे अपि ततो विराट जायत विराजो अधिपुरुषः अजातो अतिरचित पुष्पाभिमतो पुरः तस्मादिन्या सर्वभूतः संवृतं बृहदाजं पशुस्तान् चक्रे वायव्यानारण्यग्राम्याश्च ते तस्मादिन्या सर्वभूतरिचः सामान्यनिरे छन्दा कुशिनिरे तस्मादयुत
तस्मादजायत तस्मादश्वा अजयं ददेगे च भयरतः गावो तस्मादन्या सर्वभूतः संवृतं मृगदाजं पशुस्तां चक्रे वायुमनारं ग्राम्याशदे तस्मादन्या सर्वभूतारिचः साम विजिरे छन्दाभूषिरे तस्मादजायत तस्मादश्वा अजयं ददेगे च भयरतः आवो हजनिरे तस्मास्माजात अजवयतं जदनं वारि वृक्षन् पुरुगं जातमरत तेन देव अयजन्त सत्यारिकयशति पुरुगं गददहु कातिदाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किं रूपादौ चेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः ऋतः ऊरु तदशद्वैषः वदाङ्कुशूद्रो अजायत चन्द्रमा मनसो जाचक्षुः सूर्यो अजायत श्रोत्रादशप्राणशङ्कादग्निरजायत नाभ्यासीदं दर्शको शीष्णोर्द्यौ समवर्तताभ्यामो दृशा श्रोत्रा तथा लोकायन् तत्पुरुषेण हविघासेवाजमदन्वदा वसन्तोऽस्यासीदाज्यं ग्रीकमध्वशर्षभिः सप्तास्यासन्वरितस्त्रैः कृताः देवाचनं तन्नवान अवदरन् पुरुगं पशुम चचनेन दमयं तदेवास्तानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सजन्तपूर्वे साध्याः सन्ति देवाः संवृतः पृथवैरस च विश्वकर्मणः समवर्तताग्रे तस्य दष्टाविदुरुभावेजिदन्मर्तस्य देवध्वजानमग्रे वेदाहमेतं पुरुगं अहं तमादित्यवर्णं तमसा परस्ताद् तमेव विदित्वादिमृतुमेदिनन्यापन्था विजते जनाय प्रजापतिश्रति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्त्रभुवन विश्वाजो देवेभ्य आतपदिजो देवानं पुरो इतः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मण जनयन्तो देवा अग्रे तद्ब्रुवञ्जस्त्वैवं ब्राह्मणो विजयस्य देवा असन्वसे श्रीश्चते लक्ष्मी च पत्न्या होरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं कृष्णन्निगाणामयिगाण सर्वलोकमयिगाण हरिः ॐ महाशोषिषाणो वृषभो नवीमो घनगणः शोभणशरिगणेनाम्ब सङ्क्रन्दनो निमिष एकवीरशतकुसेन अजयस्वागमिन्द्र सङ्क्रन्दनेन निमिषेन शृण दुदकारुश्रवणेन शृणोदीन्द्रेण जयदस्य हदन्युदो नरैकुवस्तेन सैकुवस्ते सनिखं गिर्वसि सकुसृष्टा स यद इन्द्रो गणेन सकुसृष्टाजि सोमपाव उषदुग्रदन्नवा व्रतीता विरसा बृहस्पदे परिदेयारते नरश्वं द्रवमादमानः प्रभञ्जनसेना प्रवृणो युधायन स्मागमे दविदारथानं बलौजनस्तविरः प्रवीरः साधमानमाजी सहमान उग्रः अभिवीरो अभिस्त्वास ओजा चैत्रविन्दरथवा दुष्टगोविद गोत्रविदं गोविदं द्रवावं जयन्तमज प्रवृणं तमोजस इमघोषजात अनुवीरद्वविन्द्रघोषगायो अनुसगौरवद्वम् अभिगोत्राणि सहसागहमानोदयो वीरः शतमन्युरिन्द्रः वृषवणः पृतनाघटद्योऽस्माककोशेन अवधप्रयसु इन्द्र आसाणेता बृहस्पति दक्षिणाजनः पुर एतु सोमः देवसेनानामभिभञ्जतेन यजन्तेन मरुतो जन्धुग्रह्म इन्द्रस्य विष्णुवरुणस्य राज आदित्यानामरुता उषदग्रह्म महावनस्य वनच्यवाणं दोषो देवानां जयता उदस्ताद उदरिगयामगवन्नायुधानस्त्वनामगानामनाङ्गुषि उद्रित्रहन्वाजिनान् वाजिनुद्रथं जन्तु गोखाः अस्माकमिन्द्र समृद्धे गुद्वदे अस्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उदरे भवन्तस्मा उदेवा अवता हवेगो अमेकं चित्तं प्रतिलोभयन्ति गृहाणाङ्गानुपे परहि अभिप्रेष्यो गैरन्धेना मित्रास्तमसा सजन्तं अवशिष्टा परवत्सर्वे ब्रह्मसगु शीते गच्छा मित्रा प्रवस्यमामिकं कञ्चनोषिका प्रेता जयता नर इन्द्रो वा शर्वचदु उग्रावाः सन्तु बाहवो न त्रिजा यथा सदा असौ जासेन मरुतः परेघमव्यै इन ओयस्वर्धमानाताङ्गो हततमसवृथामि अन्यो अन्नजानन्नद्रवाण सम्पतं दिगुमारविशिखतन्न इन्द्रो बृहस्पतिः शर्मज दुष्वाह शर्मज छदो मर्माणि ते वर्मणा च दयामि सोमस्वाराजामृतेन उपस्थाम्मा उरुर्वर्यो वरुणस्ते गृणोतु दयं तन्त्वानुदेवा वदन्तु
हरि ओम विराट बृहस्पतिवद सौम्यम मध्वायुर्दर्शनपदक विरुद्धम भवतरुदोज अविरचित्वना प्रजाः कुपोकपुरुधा विराजते उदुत्यं जातवेद सन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेना पावकजशसागुरं यन्तं जनानुतं वरुणवशसे देव्यावद्वर्जो वा गतघोरतेन सूर्यध्वज मध्वाजनगो समञ्जाते तं प्रध्नतायं वेनचित्रं देवानं तं प्रध्नता पूर्वथाश्वते मदा ज्येष्ठदातिं परिकलगु सर्विदं प्रदेचीनं नृजनं दोहसे धुनिवासं जयन्तमनुया सुवर्धसे अयं वेनशोधय वृष्णिगर्भज्योतिजरायुरजसो विभाने इममवागुसङ्गमे सूर्यशशिशं विभ्रामति विरिहन्ति चित्रं देवानामुदगादनेकं चक्षुर्मित्रस्य वरुणस्य याग्ने आप्राधा वा पृथवे अन्तर्षगो सूर्य आत्मा जगदशदुगश्च न इडाभिवृद्धते सुसस्य विश्वानरः सविता देव एतु अभियताजवाणो मत्सथाणो विषं जगद्वित्वे मनीग यदद्य गच्छ वृत्रहं दुदगा अभिसूर्जा स्रवं तदिन्द्रदेवसे तरणि विश्वदर्शतो ज्योतिष्करते सूक्ष्ममाभासिरोचनम् तत्सूर्यस्य देवत्वन्तन्महित्वं मध्यकर्तुर्विततगु सञ्जवार जद्देदयुक्त हरितः सतस्तात्रात्रैव सस्तानुते सीमस्मै तन्मित्रस्य वर्णस्य विचक्षे सूर्यो रूपं कृणुते देवरूपस्ते अनन्तमन्नदृशपाजाः क्षणधरितः संवरन्ते वणमहासि सूर्यवणदित्यमासि सतीधा देवमासि वत्सुश्रवसमहासुत्रदेवमहासि वह्नः देवानमसुर्जः पुरोहितो विभुज्योतिरदाभ्याम् आश्रयन्त इव सूर्यं विश्वजन्त्रक्षवक्षद वसो निजाते जनमान ओजसा प्रतिभागं नदे दिवा अद्यदेवा उदिता सूर्यस्य निरगुहसः विवृता निरवद्यात् तं नो मित्रो वरुणो मामं तामदिः सिन्धु पृथ्वी उदद्यौ आकृष्णेन रसा वर्तमानो निवेशय नमृतामृतं च हिरण्ययेन सविता रथेन देवो जातिवो न निवसन् ओं भूर् ओं वः ओं स्वः हरिः ओं नमस्ते रुद्रहम्यव उतो दैगवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवा तनूरघोर अवगाशनीतया नस्तन्वासं तमया गिरिशं ताभिजागशी चामिगुं गिरिशं तहस्ते विवर्गस्तवे शिवां गिरिद्रतां पुरुमाहि गुसेः पुरुगं जगता शिवेन वचसा त्वा गिरिशाच्छा वदामसि जता नः सर्वमि जगत्स्वगो सुमना असदा अद्यवोचदधिवक्ता व्रतमो देव्यो विकक अहिष्यसरं जम्भयन् सर्वाच धान्यो धराचे परा शुभा असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जय चेन गुरुद्रावितो दिशुधृताः सहद्रशो विघा गुहेड एमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रं ददृश्रं नुदः जः सदृष्टो मिरडायातिनः नमोऽस्तु नीलग्रीवाय सहद्राक्षाय मेढुगे अतो चे असिद्वान्दोऽहं तेभ्यो करं नमः प्रमुञ्चधन्वनस्तमुभयोराज्ञवर्जम् यशते हस्त इघवा पराता भगवो भव विचन्दनो कवर्दिन विशल्यमाणवाहुत अनेशं नस्य जा इकव आहुरस्य निगम गते जाते तिर्मे दुष्टमस्ते बभूवते धनो तयास्मान् विश्वत्मयक्ष्मया परिभुजा परिते धनो हे तिरस्मा गृणतु विश्वतः अतो च इगोदिस्तवारे अस्मं निदेहिदम् अवदत्य धनुष्वगो सद्राशशते गुदे निशिर्जशल्याण मुखा शिवो न सुमना भव नमस्त आयुधाय न तदाश्नवे उभव्यामुदते नमो बाहुव्यं तवदङ्घने वानो महं तमुतमानो अर्वकम्बान उक्षं तमुतवान उक्षितं नो वदे वितरं तमातरं मानः प्रियस्तन्नवृद्रारेरिगः आनस्तोके तनये मान आयुके मानो गोकुमानो अश्वे कुरेरिगः आनो वीरानुद्रवामिनो वदेर्हविवन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो
ऋषेभ्यो हरिकेशेभ्यः वसूनां हताय नमो नमो शमिन्दराय त्रिखीमते पतेनां हताय नमो नमो हरिकेशाय पवेदिने पुष्टानां पताय नमो नमो बबलुषाय व्याधिने नाना पताय नमो नमो भवस्य हेतये जगदां पताय नमो नमो रुद्राय तदायिने क्षेत्राणां पताय नमो नमः सूताय हन्तैवनानां पताय नमो नमो रोहिताय स्तपताय दीक्षाणां पताय नमो नमो भुवन्तये वर्षदायुगदेनां पताय नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पताय नमो नमः उच्चैर्घोषाय क्रन्दयते पतेनां पताय नमो नमः कृष्णाय कृष्णाय तात्वा सत्वानां पताय नमो नमः सहमाय निव्याधिन अव्याधिनीनां पताय नमो नमो निगङ्गिणे ककुवायस्तेनानां पताय नमो नमो निचरवे परिचराय रम्यानां पताय नमो नमो वञ्चते परिवञ्चते स्थायोनां पताय नमो नमो निगङ्गिण इकुतिमते स्करणां पताय नमो नमः श्रीकायभ्यो जिगाकुसद्भ्यो विष्णुदां पताय नमो नमो श्रीमद्भ्यो नक्तं चरद्यो विक्रेन्तानां पताय नमः नमः पुष्णिगिणे गिरिचराय कुलुञ्चानां पताय नमो नमः एकमद्भ्यो धन्वा विभश्चवो नमो नमः आतन्वानेभ्यः प्रतिददाने वश्चवो नमो नमः आयच्छद्यो सदवश्चवो नमो नमो विसृजद्यो विददश्चवो नमो नमः स्वपद्यो जागृश्चवो नमो नमः शयानेभ्य आसेने वश्चवो नमो नमस्तिष्ठद्भ्यो दावद्वश्चवो नमो नमः सभाभ्यः नमः सभाभ्यः सभापतिवश्चवो नमो नमो शेभ्यो सभापतिवश्चवो नमो नमः आव्याधिनेभ्यो विद्व्यन्ते वश्चवो नमो नमः उगणाभ्यस्त्रिगुहते वश्चवो नमो नमो गणेभ्यो नमो गणेभ्यो गणपतिवश्चवो नमो नमो व्रातेभ्यो व्रातपतिवश्चवो नमो नमो वृषेभ्यो वृषपतिवश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानि वश्चवो नमो नमो रथभ्यो अरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्गृहे त्रिवश्चवो नमो नमो महद्भ्यो अर्वकेभ्यश्चवो नमो नमः नवतच्छभ्यो रथगारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निघादेभ्यः भुञ्जिष्टेभ्यश्चवो नमो नमः स्वनिभ्यो मृगायुभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपताय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः गवर्धिने च युक्तकेशाय च नमः साद्राक्षाय च सदम्ध्वने च नमो गिरिशाय च शिविविष्टाय च नमो मेदुष्टमाय च घुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वारिकेयसे च नमो वृधाय च सव्रते च नमो ग्राय च प्रथमाय च नमः आशवे च वीराय च नमः शीघ्राय च शेभ्याय च नमः ऊर्म्याय च वसंज्ञाय च नमो नाधीयाय च देव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च भगल्वाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसंज्ञाय च नमः उर्वजाय च हल्याय च नमो वन्याय च कक्षायाय च नमः सर्वाय च प्रतिश्रवाय च नमः आशुखेण च सुरताय च नमः शूराय च भवेदिने च नमः
नमो बिल्विने च कवचिने च नमो वर्मिने च वरुतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो निगमगिणे चेगुदिमते च नमस्तीक्ष्णे कवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नेत्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च देव्याय च नमो देष्टानमो च नमो नादेयाय च वैशन्ताय च नमः भूभ्याय नमः भूभ्याय च वट्याय च नमो वेद्याय च तव्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ह्याय च नमो वाद्याय च रेख्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्भवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवदाय च दुरेवदाय च नमो हन्त्रे च हनियसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वार्जाय च च नमः प्रतरणाय चोद्धरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शव्याय च भिन्याय च नमः सिगत्याय च प्रभाजाय च नमः जिज्ञोशिलाय च शयनाय च नमः कपर्दिने च पुलस्थये च नम इरिण्य च प्रवत्याय च नमो वर्जाय च गोष्ठ्याय च नमस्तल्याय च हीर्जाय च नमो हृदयाय च निवेद्याय च नमः काट्याय च वरिष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुसव्याय च रजस्याय च नमो लोप्याय चोलभ्याय च नम ऊर्जाय च सूर्याय च नमः कर्णाय च पर्णशदाय च नम उद्गुर्मणाय च विघ्नते च नम आकिलते च नम इकुग्रद्यो धनिर्षभो नमो वः हिरिकेभ्यो देवानां हृदयेभ्यो नमो विच्छिन्नतकेभ्यो नम अनिरिहतेभ्यः द्रवेयं दशस्वते दरिद्रनीललोहिता आसां प्रजानां मेघ्वां पशूनां भीर्मा रोगमोचनः किञ्चन ममता इमा रुद्राय तवसे कपर्दिने च यद्वीरा च प्रवरा महे मतिः यथा शमस्वधिपदे चतुर्पदे विश्वं पुष्टं ग्राम्ये अस्मिन्ननातुरं मा जाते रुद्रशिवा तनोः शिवा विश्वा वेघजी शिवर्तस्य वेघजी गयानो मृडजीवसे परिणो रुद्रस्य तु वर्णतु परित्वे अस्य दुर्मतिरगायो भवस्थिरामगरस्वामी भस्तो गायतयनाय मृडा ये दुष्टतम शिवतव सुवना भव परमे वृक्ष आयुधं निधाय कृतिं वसन आचर विनागं वृदागहे विगिरिद्रविलोद नमस्ते अस्तु भगवा जास्ते सहस्रगुहे तयो यवसं निवपं दुताः सहस्रणी सादृशो बाहवो तव एतयः तासामीशानो भगवः पराचीना मुखाग्रदे असंजातः सहस्राणि रुद्रा अधिभूम्यां तेघागुसहस्रयो जने वदन्वा इतन्मसि अस्मिन् निरन्तरणवेतरिक्षे भवादि तेघागुसहस्रयो जने वदन्वा नितन्मसि नीलग्रीवाः शितिघण्टाः रुद्राः उपश्रिताः तेघागुसहस्रयो जने वदन्वा नितन्मसि नीलग्रीवाः शितिघण्टाः श्रवादः क्षमाचराः तेघागुसहस्रयो जने वदन्वा इतन्मसि जे विषभुषपिञ्जरा नीलग्रीवाः
विलोहितः देहागुसहस्रयोजने वदन्वा नितन्मसि जे भूतानामधिपदय विशिखासः कवर्दिनः देहागुसहस्रयोजने वदन्वा नितन्मसि जे पदां पतिरच एलवृदा आयुर्धः देहागुसहस्रयोजने वदन्वा नितन्मसि ये तीर्थान् प्रचरन्ते श्रीकाहस्तां निकञ्जिणः देहागुसहस्रयोजने वदन्वा नितन्मसि ये नेकुविद्यन्ते पात्रे कुपिवतो जनाम्ना एकागुसहस्रयोजने वदन्वा नितन्मसि य एतावन्तशभूयागुससदिशरुद्रविस्तिरे देगागुसहस्रयोजने वदन्वा नितन्मसि नमो रुद्रभ्यो जे दिविजय संवरेकमिकवः तेभ्यो दश प्राचीर्दश दशिण दश प्रतीचीर्दशोति चीर्दशोद्वाह तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्श्चनो द्वेष्टितमेकं जम्बे तद्मः नमो रुद्रभ्यो जयन्तरिजेकां वात इकवः तेभ्यो दश प्राचीर्दश दशिण प्रतीचीर्दशोति चीर्दशोद्वाह तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तुश्चनो देष्टितमेकं जम्बे तद्वः नमो श्रुद्रभ्यो ते जीविकेकं वरिकमिकवः तेभ्यो दश प्राचीर्दश दशिण दश प्रतीचीर्दशोद्वाह तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयश्चनो देष्टितमेकं जम्बे तद्वः स्वाहा ॐ स्वाहा ॐ वः ॐ भुः ॐ वयको सोमव्रते तव मनस्तनुवृतः प्रजावन्तः सचेमहे एकते रुद्रभागाः सहस्रं विगयतञ्जोगसु स्वाहा एकते रुद्रभाग आगुस्ते पशुः अवरुद्रमधिमय्यवदेवं त्र्यम्बकं यथा न व्यसुकृत्यथा न श्रेयसुकृत्यथा न व्यवसाय यातवे खजमसि वेखजं गविश्वाय पुरुषाय वेवयम् सुखं मेघाय मेघैत्रम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वा उर्वारुकवन्दनामृतमुक्षीममृता त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनं वा उर्वारुकवन्दनादितमुक्षीमामुतः एतते रुद्रवसन्तेन परमो जवतोतिः अवततन्वा पिनागावसः कृतिवास ऐगोसन्नः शिवोतिः श्रायुकं जमदग्नेः कश्यप्रायुकं जगदेवे कुर्या युगन्तन्नस्त्रायुगं शिवो नाम सुस्वदिस्ते पिता नमस्ते अस्तु माहि गोसेः निवर्तयाम्यायुहेनाद्याय प्रजनाय रायस्वोग यशुव्रजा स्वा यशुवीर्जाय हरिः ॐ उग्रच्छवीमच्छद्वान्तश्च ध्वनिश्च सहस्रवांशादुगिवाच कृषिवाः स्वाहा अग्निगुहृदयेन शनिगुहृदयाग्रे न पशुपति कृष्णहृदयेन भवं जगन्नाथ सर्वं मदस्नाभ्यामेशं मन्युना महादेववन्तः औरश्वेनो उरन्देवं वष्टुनष्टनो सिंहे निघोषाभ्यां उरल्लोहितेन रुद्रगुसोवृते रुद्रं दोर्वित्रिन्द्रं प्रकटितेन मरुतो बलेन साध्यं प्रमुधावस्य कण्ठगुर्द्रशं परशं महादेवस्य चक्रच्छर्वस्य वन्तु पशुपतेः पुरी तत हरिः ॐ वाजस्यमे व्रसवच्यमे प्रयदिष्यमे प्रसिद्धिष्यमे धीतिष्यमे गलदिष्यमे स्वरस्यमे श्लोकस्यमे श्रवस्यमे श्रुतिष्यमे ज्योतिष्यमे स्वच्छमे जतनेन कल्वन्ताम्बा रावणश्चमे बाणश्चमे व्यानश्चमे शुच्चमे चित्तं च आधीतं च मे वाक्चमे मनश्चमे चक्षुषमे श्रोत्रं च मे दशचमे बलं च मे जतनेन कल्वन्ताम्बा पूजश्चमे सचम आत्मा च मे तनु च मे शर्म च मे वर्म च मे गानि च मे सेनि च मे भरोगुगि च मे शरीराणि च आयु च मे जरा च मे जगनेन कल्वन्ताम्ब ज्येष्ठं च आधिपत्यं च मे मन्यु च मे वामश्च मे वश्च मे वश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रीतिमा च मे वरिहिमा च मे द्रागिमा च मे वृद्धं च मे वृद्धिश्च मे जगनेन कल्वन्ताम्ब सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे विश्वं च मे च मे क्रीडा च मे बोधश्च मे जातं च मे गणिकबाणं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्वन्ताम्ब वृतं च मे वृतं च मे यशवं च मे नामय च मे जीवातु च मे
दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सोगा च मे सुदिनं च मे जदनेन कलं दाम्ब चन्ता च मे धृता च मे क्षेम च मे धृतिः च मे विश्वं च मे मह च मे संव्य च मे जात्रं च मे सु च मे प्रसो च मे शेरं च मे लय च मे जदनेन कलं दाम्ब चंच मे मय च मे प्रियं च मे नुगाम च मे गाम च मे सोमन च मे भग च मे द्रविणं च मे भद्रं च मे श्रेय च मे वसिय च मे यश च मे जनेन कलं दाम्ब ऊर्च मे स्मृता च मे पय च मे रस च मे घृतं च मे मधु च मे सौदि च मे सविति च मे कृषि च मे विष्टि च मे जयत्रं च मोदित्यं च मे जनेन कलं दाम्ब प्रे च मे राय च मे पुष्टं च मे पुष्टि च मे विभु च मे प्रभु च मे भूर्णं च मे भूर्णं च मे भूर्णधरं च मे भूयवं च मे चित्तं च मे नं च मे तुच्च मे जनेन कलं दाम्ब वित्तं च मे विदयं च मे भूतं च मे भविष्य च मे सुगं च मे सुपत्यं च मे हृदं च मे हृदि च मे क्लिप्तं च मे क्लिप्ति च मे मति च मे सुमति च मे जनेन कलं दाम्ब प्रिय च मे जवा च मे मागा च मे तिला च मे उद्गा च मे कल्लवा च मे प्रियंगव च मे नव च मे श्यामागा च मे नीवारा च मे गोधुमा च मे मसुरा च मे जनेन कलं दाम्ब अश्वा च मे मृतिका च मे गृह च मे पर्वता च मे शिखता च मे वनस्पतय च मे हिरण्यं च मे श्यामं च मे लोहं च मे शेषं च मे द्रवु च मे जनेन कलं दाम्ब अग्नि च म आप च मे विरुद्ध च म ओहदय च मे कृष्णवच्या च मे कृष्णवच्या च मे ग्राम्य च मे पशव अरण्य च मे वित्तं च मे वित्ति च मे भूतं च मे भूति च मे जनेन कलं दाम्ब वसु च मे वसति च मे कर्म च मे शक्ति च मे तच्च मे एम च मे इत्या च मे गति च मे जनेन कलं दाम्ब अग्नि च मे इंद्र च मे सोम च मे इंद्र च मे सविता च मे इंद्र च मे सरस्वती च मे इंद्र च मे ओगा च मे इंद्र च मे बृहस्पति च मे इंद्र च मे जनेन कलं दाम्ब मित्र च मे इंद्र च मे वरुण च मे इंद्र च मे धाता च मे इंद्र च मे त्वष्टा च मे इंद्र च मे मरुद च मे इंद्र च मे विश्वे च मे देव इंद्र च मे जनेन कलं दाम्ब पृथ्वे च मे इंद्र च मे अंतरिक्षं च मे इंद्र च मे द्यौ च मे इंद्र च मे समा च मे इंद्र च मे नक्षत्राणि च मे इंद्र च मे दिशश्च मे इंद्र च मे जनेन कलं दाम्ब अग्गुषु च मे रश्मि च मे दावय च मे दीपति च मे उपागुषु च मे दर्जा च मे इंद्रवायव च मे मैत्र वरुण च मे अश्वनिन च मे प्रतिप्रस्थान च मे शुक्र च मे मंति च मे जनेन कलं दाम्ब अग्रेर च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च मे इंद्रान च मे महावैश्वदेव च मे मरुद्वतया च मे निकेवल्य च मे साविति च मे सारथ च मे पात्रिवति च मे हरियोजन च मे जनेन कलं दाम्ब ध्रुव च मे जमसा च मे वयव्यने च मे द्रोणकलश च मे रावण च मे दिखवने च मे भूतवीर च मे आदवनीय च मे वेदि च मे भरी च मे वृत च मे स्वगागार च मे जनेन कलं दाम्ब अग्नि च मे घर्म च मे कर च मे सूर्य च मे प्राण च मे सवित च मे पृथिवी च मे दिदिश मे द्यौ च मे गुलया चकवारायोदिश च मे जनेन कलं दाम्ब वेदं च मे रज च मे तप च मे संव च मे होरात्रे पूर्वष्टिवे वृद्रसन्तरे च मे जनेन कलं दाम्ब एका च मे स्र च मे स्र च मे पंच च मे सत च मे नव च मे एक च मे एकदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सतदश च मे सतदश च मे नवदश च मे नवदश च मे एकाविंशति च मे एकाविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पंचविंशति च मे पंचविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशति च मे एकत्रिंशति च मे त्रयस्त्रिंशति च मे जनेन कलं दाम्ब चतुर्दश च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशति च मे चतुर्विंशति च मे अष्टाविंशति च मे
द्वात्रिगु सचमे द्वात्रिगु सचमे कत्रिगु सचमे कत्रिगु सचमे चतुर्चत्वारिगु सचमे चतुर्चत्वारिगु सचमे अष्टाचत्वारिगु सचमे जतने नगरं दाम्ब त्रवे चमे द्यवार्चमे द्वितीयो हे चमे पंचाविचमे त्रिवसचमे त्रिवसाचमे तृजवार्चमे तृजो हे चमे जतने नगरं दाम्ब पष्टवार्चमे पष्टौ हे चम उचाचमे वसाचमे ऋषवचमे वेहंचमे ऋडवाचमे धेनुचमे जतने नगरं दाम्ब वदय स्वाहा प्रसवय स्वाहा बीजाय स्वाहा प्रतवे स्वाहा वसवे स्वाहा रवदाय स्वान्यमुदाय स्वाहा उदाय विनघोषिणाय स्वाहा विनघोषिणाय अन्ताय स्वाहा अन्ताय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्तिराणि मित्रायन्ता सिजमन ऊर्जे त्वा पृष्ठे त्वा प्रजनन्त्वाधिपत्याय आयुर्जतनेन ताम्बा प्राणो जतनेन क्लवताम्बा चक्षुर्जतनेन ताम्बा श्रोत्रं जतनेन क्लवताम्बा वाजनेन ताम्बा मनोजनेन ताम्बा महात्मा जनेन कल्पताम्बा ब्रह्मा जनेन ताम्बा ज्योतिर्जनेन ताम्बा पुष्वर्जनेन ताम्बा पृष्ठं जनेन ताम्बा जजोजनेन स्तोमच्चरितस्तामच वृरच्छं चरतं धरञ्च स्वर्देवा अगन्वामृतां प्रजापतेः प्रजा अवम्मवेट् स्वाहा हरि ओं मारितं वाचं प्रपद्ये मनोजो प्रपद्ये साम्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजा सहोजो मयि प्राणं पानो जन्मे छिद्रं चक्षुर्हृदय समनसो वाक्रीणां बृहस्पतिर्वदधातु शन्नो भवतु भुवनस्पतिः भूर्भुवस्वः गया निक्षिद्र आभुवधूति सदा वृदा गया चतुष्टया वृदा वस्वासत्यो मदनाम गोहिष्ठमचदन्दतः दृढाजिदारुजे वसु अभिगुणः सखीनामविदचरित्रिणां शतं भवास्योतिवे गया त्वन्यहूत्य विप्रबन्धसे मृगन्ध गया स्तोत्रेभ्य आवरा इन्द्रो विश्वक्षराजते छन्दो अस्तुतिपदे चतुपदे शन्न मित्रः शं वरुणः शन्न भवतर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुग्रमः शन्नो वातः अवतागो शन्न समुद्रसूर्यः शन्न कनिकृदेव प्रजन्यो अविवरेगतो अहनिशं भवन्तु नः शगुरात्रि प्रतिधेयतां शन्न इन्द्राग्निमवतामवोभिः शन्न इन्द्रापूगणा वाजसादौ शमिन्द्रासुमिदय संजो शन्नो देवीरविष्टय आवो भवन्तु पीतये संजोरविश्रवन्तो नः शोना पृथिवीरभुवनिच्छरा निवेशनि यच्छानः शरणकृतः आभूष्टामयो भूस्थान ऊर्जे ददातन महेरण यशसे यो वा शिवतमुरस्य वाजयते हनः उषधीर्य मातरः तस्मा अरङ्गममुष्यजिन्वत आभोजनयता च नः जौ शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरावः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्श्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति धृतेन्द्रगुहमामित्रस्यमा चक्षुषा सर्वाणि भूतानि समिषन्तां मित्रस्यं चक्षुषा सर्वाणि भूतानि समिष्य मित्रस्य चक्षुषा समीक्षामहे धृतेन्द्रगुहमा ज्योत्के संज्योत्के संदृशिव्यासं नमस्ते हर्षोचिके नमस्ते अस्वर्चिके अन्यास्ते अस्मद्बन्धुदयः पावको अस्मद्भगो शिवो भव नमस्ते अस्तु विद्युते नमस्ते सानितनवे नमस्ते भगवनस्तु तथा स्वाहा समीहसे जतो यथा समीहसे ततो न अभयं गुरुचन्दः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रेण आव ओखदया सन्मित्र्या तस्मै जो स्वां ज्येष्ठे च ओं मा तक्षक्षरुदेवहितं गुरशाचुक्रमुच्चरत पश्येम शरदा शतं जीवे मा शरदा शतगो शृणुयाम शरदा शतं प्रभवाम शरदा शतमदेनाशाम शरदा शतं दूचय भुवश शरदा शतात् हरिः ओं मा स्वस्ति न इन्द्रो वृतश्रवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारिषो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ मा भयः वृतव्या भयो गदे गुपयो दिव्यं दरिक्षे वयोधाः वयस्पतिः प्रदिशः सन्तु मयं मा ॐ मा विष्णुरराटमसि विष्णु
क्षत्रेस्तो विष्णु सूरसे विष्णु ध्रुवसे वैष्णवसे विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा आदित्य देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्समाद् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ओम घोरेभ्यो घोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः ओम तदपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानां सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा अस्तु सदा शिवोम् ओम शिवो नाम सुस्ते पिता नमस्ते अस्तु मामाहि गोसे निवर्तयाम्यायुधेनाद्य यप्रजनाय रायसोद यशुभजा स्वाय सुवीर्याय ओम द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथ्वी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः स्वाहा शान्तिरेति ओम सर्वेषां वा एकवेदाना घोरादो यस्सां सर्वे कामे वैनामे तद्वेदाना घोरासेना विकिञ्चति ओम शांति शांति सुशांतिर्भवतु अनेन श्रीरुद्राभिषेकर्मणः श्री भवानी शंकर नर्मदेश्वर महारुद्र प्रियंतां सदाशिवर्पणमस्तु। जय श्री शंकर भोलेनाथ की जय।